आचार रसायन चरक चिकित्सा रसायन पादः सत्यवादिनम् अक्रोधं निवृत्तं मध्यमैथुनात् अहिंसकमनायासं प्रशान्तं प्रियवादिनं जपशौच परं धीरं दाननित्यं तपस्विनं देवज्ञो ब्राह्मणाचार्य गुरुवृद्धार्चनेरतम् अनृशंसस्य परं नित्यं नित्यं करुणवेदिनं समजागरणस्वप्नं नित्यं क्षीरघृताशिनं देशकालप्रमाणज्ञं युक्तिज्ञम् अनहङ्कृतं शस्ताचारम् असङ्कीर्णम् अध्यात्मप्रवणेन्द्रियम् उपासितारं वृद्धानाम् आस्तिकानां जितात्मनां धर्मशास्त्रपरं विद्यात् नरं नित्यरसायनं गुणैरेते समुदितैः प्रयुङ्क्ते यो रसायनं रसायनगुणान् सर्वान् यथोक्तान् समश्नुते इति आचाररसायनम्।